ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीन्नामभित्रयवतु। गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। यार लास्ट टाइम। மாலதி. மாலதி, எம் எம்ல மாலதி முடிஞ்சுங்க. ஓகே, Namagiri Ravindran. Hari Om. एका च मे तिस्रश्च मे। एका च मे तिस्रश्च मे, एका च मे तिस्रश्च मे। पञ्च च मे सप्त च मे। पञ्च च मे सप्त च मे, पञ्च च मे सप्त च मे। नव च मयेकादश च मे त्रयोदश च मे। नव च मयेकादश च मे त्रयोदश च मे, नव च मयेकादश च मे त्रयोदश च मे। त्रयोदश च मे पञ्चदश च मे। त्रयोदश च मे पञ्चदश च मे, त्रयोदश च मे पञ्चदश च मे। सप्तदश च मे नवदश च मे। सप्तदश च मे नवदश च मे, सप्तदश च मे नवदश च मे। एकविंशतिश्च मे त्रयोविंशतिश्च मे। एकविंशतिश्च मे त्रयोविंशतिश्च मे, एकविंशतिश्च मे त्रयोविंशतिश्च मे। पञ्चविंशतिश्च मे सप्तविंशतिश्च मे। पञ्चविंशतिश्च मे सप्तविंशतिश्च मे, पञ्चविंशतिश्च मे सप्तविंशतिश्च मे। नवविंशतिश्च म एकत्रिंशच्च मे। नवविंशतिश्च म एकत्रिंशच्च मे, नवविंशतिश्च म एकत्रिंशच्च मे। त्रयस्त्रिंशच्च मे चतस्रश्च मे। त्रयस्त्रिंशच्च मे चतस्रश्च मे, त्रयस्त्रिंशच्च मे चतस्रश्च मे। अष्टौ च मे द्वादश च मे। अष्टौ च मे द्वादश च मे, अष्टौ च मे द्वादश च मे। अष्टौ च मे द्वादश च मे। अष्टौ च मे द्वादश च मे, अष्टौ च मे द्वादश च मे। षोडश च मे विंशतिश्च मे। षोडश च मे विंशतिश्च मे, षोडश च मे विंशतिश्च मे। चतुर्विंशतिश्च मेऽष्टाविंशतिश्च मे। चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे, चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे। द्वात्रिंशच्च मे षट्त्रिंशच्च मे। द्वात्रिंशच्च मे षट्त्रिंशच्च मे, द्वात्रिंशच्च मे षट्त्रिंशच्च मे। चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे। चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे, चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे। अष्टाचत्वारिंशच्च मे। अष्टाचत्वारिंशच्च मे, अष्टाचत्वारिंशच्च मे। वाजश्च प्रसवश्च। वाजश्च प्रसवश्च। वाजश्च प्रसवश्च। बीजश्च क्रतुश्च सुवश्च। बीजश्च क्रतुश्च सुवश्च। बीजश्च क्रतुश्च सुवश्च। मूर्धा च। मूर्धा च। मूर्धा च। व्यश्नियश्चान्त्यायनश्चान्त्यश्च। व्यश्नियश्चान्त्यायनश्चान्त्यस्य। व्यश्नियश्चान्त्यायनश्चान्त्यस्य। भौ वनश्च भुवनश्चाधिपतिश्च। भौवनश्च भुवनाधिपतिश्च। भौवनश्च भुवनाधिपतिश्च। भौ वनश्च भुवनश्चाधिपतिश्च। भौवनस्य भुवनाश्चाधिपतिश्च। भौवनस्य भुवनाशाधिपतिश्च। भुवनश्चाधिपतिश्च। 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 भौ वनश्च भुवनश्चाधिपतिश्च। भौवनस्य भुवनश्चाधिपतिश्च। भौवनस्य भुवनश्चाधिपतिश्च। प्रेमाजी। Yes, ji. एक एक एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे। नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे। एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे। एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे। नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे। नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे। नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे। नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मेऽष्टौ च मे। नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे सदस्रश्च मे षौ च मे। नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे सदस्रश्च मे षौ च मे। द्वादश च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेऽष्टाविंशतिश्च मे। द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे। द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे। द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे। द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च यज्ञियश्चाध्यायनश्चाध्यश्च भुवनश्च भुवनश्चाधिपतिश्च व्यग्नियश्चाध्यायनश्चाध्यश्च भुवनश्च भुवनश्चाधिपतिश्च. Thank you, Ji. Hari Om. एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे। चतुश्चत्वारि गुंसश्च मे अष्टाचत्वारि गुंसश्च मे षट्त्रिगुंसश्च मे चत्वारि गुंसश्च मे चतुश्चत्वारि गुंसश्च मे अष्टचत्वारि गुंसश्च मे षट्त्रिगुंसश्च मे चत्वारि गुंसश्च मे चतुश्चत्वारि गुंसश्च मे अष्टाचत्वारि गुंसश्च मे वाचश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्णियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। वाचश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च वैष्णियज्ञान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। वाचश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च वैष्णियज्ञान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। Pankaja Mahesh. Hari Om ji. एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे। नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे। नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे। नव च मे एकादश च मे त्रयोदश च दश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे। नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे। नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे। नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे। This gum is up only in Saptavigum. Rest everything it's a flat one. Okay, just be careful. Okay. नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे। नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे। नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे। द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे। द्वादश च मे षोडश च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे। 12 च मे 16 च मे 20 मे 24 मे 28 मे 32 मे 32 मे 36 मे 40 मे 44 मे 48 मे 32 मे 36 मे 40 मे 44 मे 48 मे 32 मे 36 मे 40 मे 44 मे 48 मे 48 मे वाचश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्णियश्चान्त्यायनश्चान्त्यश्च बहुवनश्च भुवनश्चाधिपतिश्च 48 मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्णियश्चान्त्यायनश्चान्त्यश्च वष्णियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च 48 मे वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च वष्णियाश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च. எல்லாருக்கும் வந்துட்டா இல்லையா? வந்துட்டா? व्यष्णियश्चान्त्यायनश्चान्त्यश्च भौवनश्च वष्णियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च. Thank you. Raghavan ji. Yes, Guruji. व्यष्णियश्चान्त्यायनश्चान्त्यश्च यज्ञयश्चाञ्चायनश्चाञ्चान् भुवनश्च भुवनश्चाधिपतिश्च. व्यष्णियश्चान्त्यायनश्चान्त्यश्च. ஓகே. யக்னியश्चान् யாயனश्चान् யக்னியश्चान् சாயனश्चान्. ஓகே. शेखर जी. हाँ जी. व्यष्णियश्चान्त्यायनश्चान्त्यश्च व्यष्णियश्चान्त्यायनश्चान्त्यश्च व्यष्णियश्चान्त्यायनश्चान्त्यश्च. सुब्रमण्यम जी. व्यष्णियश्चान्त्यायनश्चान्त्यश्च व्यष्णियश्चान्त्यायनश्चान्त्यश्च. वेंकट जी. व्यष्णियश्चान्त्यायनश्चान्त्यश्च श्री विद्याशंकर जी. श्री विद्याशंकर जी. हरि ओम् जी. यस्नियश्चान्त्यायनश्चान्त्यश्च Sita Lakshmi ji. Once okay. Sita Lakshmi ji. यस्नियश्चान्त्यायनश्चान्त्यश्च. Kalarajan ji. व्यश्नियश्चान्त्ययनश्चान्त्यश्च। Shivashankar ji. व्यश्नियश्चान्त्यायनश्चान्त्यश्च। Govindarajan ji. नमस्कार। व्यस्नियश्चान्त्यायनश्चान्यश्च। Lakshmi Raman ji. व्यश्नियश्चान्त्यायनश्चान्त्यश्च। Shanti Nagapan ji. व्यश्नियश्चान्त्यायनश्चान्त्यश्च। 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 त्यायनश्चान्त्यश्च। त्यायनश्चान्त्यश्च। Bhuvaneshwari Vishwanath. व्यश्नियश्चान्त्यायनश्चान्त्यश्च। Kolappan ji. व्यश्नियश्चान्त्यायनश्चान्त्यश्च। Saroja Narayan. यश्चान्त्यायनश्चान्त्यश्च। Radhika Shashank. यश्नियश्चान्त्यायनश्चान्त्यश्च। நீங்க சொல்லுங்க। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे। एका च मे तिस्रश्च मे पञ्च च मे। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे। एकादश च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे। एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे। एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे। Sorry, द्वादश च मे षोडश च मे। एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे। षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे। 16 च मे विगुंसतिश्च मे चतुर्विगुंसतिश्च मेऽष्टाविगुंसतिश्च मे द्वात्रिगुंसच्च मे षट्त्रिगुंसच्च मे चत्वारिगुंसच्च मे चतुश्चत्वारिगुंसच्च मेऽष्टाचत्वारिगुंसच्च मे 16 च मे विगुंसतिश्च मे चतुर्विगुंसतिश्च मेऽष्टाविगुंसतिश्च मे द्वात्रिगुंसच्च मे षट्त्रिगुंसच्च मे चत्वारिगुंसच्च मे चतुश्चत्वारिगुंसच्च मेऽष्टाचत्वारिगुंसच्च मे वाचश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च वृष्णियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च। वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च। वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च। राघवन्जी। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म 11 च मे 13 च मे 15 च मे 17 च मे 19 च मे। राघवन्जी। Yes, Guruji. एका च मे दृष्टश्च मे पञ्च च मे सप्त च मे नव च मे 11 च मे 13 च मे 15 च मे 17 च मे 19 च मे एकविगुंदिश्च मे। एका च मे दृष्टश्च मे पञ्च च मे सप्त च मे नव च मे 11 च मे 13 च मे 15 च मे 17 च मे 19 च मे एकविगुंदिश्च मे त्रयोविगुंदिश्च। एकविगुंशतिश्च मे त्रयोविगुंशतिश्च मे पञ्चविगुंशतिश्च मे सप्तविगुंशतिश्च मे नवविगुंशतिश्च म एकत्रिगुंशच्च मे त्रयस्त्रिगुंशच्च मे चतस्रश्च मे ष्टौ च मे 12 च मे। एकविगुंसतिश्च मे त्रयोविगुंसतिश्च मे पञ्चविगुंसतिश्च मे सप्तविगुंसतिश्च मे नवविगुंसतिश्च मे एकत्रिगुंसच्च मे त्रयस्त्रिगुंसच्च मे सदस्त्रिगुंसच्च मे एकविगुंसच्च मे त्रयोविगुंसतिश्च मे पञ्चविगुंसतिश्च मे सप्तविगुंसतिश्च मे नवविगुंसतिश्च मे एकत्रिगुंसच्च मे त्रयस्त्रिगुंसच्च मे सदस्त्रिगुंसच्च मे चतस्रश्च मे सदस्रश्च मे चतस्रश्च मे ष्टौ च मे सदस्रश्च मे सदस्रश्च मे षोष्ठ च मे द्वादश च मे षोडश च मे विगुंसतिश्च मे चतुर्विगुंसतिश्च मे अष्टाविगुंसतिश्च मे द्वारिगुंसतिश्च मे अष्टत्रिगुंसतिश्च मे 16 च मे विगुंशतिश्च मे चतुर्विगुंशतिश्च मे अष्टाविगुंशतिश्च मे द्वात्रिगुंशच्च मे षट्त्रिगुंशच्च मे चत्वारिगुंशच्च मे चतुश्चत्वारिगुंशच्च मे अष्टाचत्वारिगुंशच्च मे। 16 मे विगुंसतिश्च सदिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वाविंशतिश्च मे षट्त्वाविंशतिश्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाविंशतिश्च मे अष्टाचत्वारिंशतिश्च मे षोडश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे चत्वारिंशतिश्च मे षट्त्रिंशच्च मे चत्वारिंशतिश्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। वाजश्च प्रजवश्च बीजश्च क्रतुश्च स्वश्च मूर्धा च யஜ்ஞானி. இது ஒரு தடவை ரிப்பீட் பண்ணுங்க. व्यश्नियश्चान्त्यश्च भुवनश्च चाधिपतिश्च वाजश्च प्रजवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च यज्ञयश्चान्यायनश्चान्यश्च भुवनश्च भुवनश्चाधिपतिश्च। Rangarajan ji, Rangarajan Sundaram. Thank you ji. Thank you ji. एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकदश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे। एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे। एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे। एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे। द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाचश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्णियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च। द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रजवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च विष्णुयश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च विष्णुयश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। रामकृष्णजी। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे द्वादश च मे। ओके, सॉरी, या एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाचश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्णियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। दश च मे षोडश च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च। प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च प्यश्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। 12 च मे 16 च मे 12 च मे 16 च मे 20 मे 24 मे 28 मे 32 मे 36 मे 40 मे 44 मे 48 मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। सरोजनारायण। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाचश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। सरोजा जी अनम्यूट। सरोजा नारायण जी। Hey, Shri Vidya Ganesh. एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च। Swaminathan ji. Sir, I am here only. Ah, okay. Saroja I called you. Ah, please chant. एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्विंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्चाभिजश्च क्रतुश्च सुवश्च मूर्धा च यष्णियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च. May intonation, just take care. மேலே ஏத்தி இருக்கணும். Okay, wherever it is down, you to chant. ஃப்ளாட்டா சொல்றேன், கரெக்டா சொல்றேன், பட் ஃப்ளாட்டா சொல்றேன், கீழே இறக்கி சொல்லணும் சில இடத்துல வேற. ஓகே, சுவாமிநாதன் ஜி. हरि ओम जी। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यक्ष्णियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च. श्रीनिधि जी. एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशतिश्च मे त्रयस्त्रिंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशतिश्च मे षट्त्रिंशतिश्च मे चत्वारिंशतिश्च मे चतुश्चत्वारिंशतिश्च मे अष्टाचत्वारिंशतिश्च मे वाजश्च प्रसवश्चाभिजश्च क्रतुश्च सुवश्च मूर्धाश्च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च. द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे शतिश्च मे was over before. Then comes शच्च मे. Okay, ji. Okay, we will continue next class. நாளைக்கு continue பண்ணுவோம். Okay. We'll chant once full, then practice பண்ணுவாங்க. முடிஞ்ச அளவுக்கு we'll see if all can chant. பாப்போம், டைம் பொறுத்து. Okay, super. Om Shanti Shanti Shanti. यदक्षर पदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समक्षपुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर। हरिः ॐ तत्सत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ श्री गुरुभ्यो नमः। धन्यवादः महोदय। नमस्कारः। Thank you. नाळिक् नमस्कारं। हरि ओम्। हरि ओम। हरि ओम जी। हरि ओम्। हरि ओम्। हरि ओम्। हरि ओम जी। हरि ओम जी। हरि ओम। हरि ओम्।